नमो नमः। सप्तमी कक्षायाः रुचिरा इति पाठपुस्तकस्य अनुशिक्षणे स्वागतम्। अद्य वयम् एकादशं पाठं पठामः। पाठस्य नाम अस्ति समवायो हि दुर्जयः। अस्मिन् भागे सविवरणं पाठवाचनं कुर्मः। आदौ पाठस्य वाचनं करोमि, अवधानेन शृण्वन्तु। पुरा एकस्मिन् वृक्षे एका चटका प्रतिवसति स्म। कालेन तस्याः सन्ततिः जाता। एकदा कश्चित् प्रमत्तः गजः तस्य वृक्षस्य अधः आगत्य तस्य शाखां शुण्डेन अत्रोटयत्। चटकायाः नीडं भुवि अपतत्। तेन अण्डानि विशीर्णानि। अथ सा चटका व्यलपत्। तस्याः विलापं श्रुत्वा काष्ठकूटः नाम खगः दुःखेन ताम् अपृच्छत्। भद्री, किमर्थं विलपसि इति। चटका वदत्, दुष्टे नैकेन गजेन मम सन्ततिः नाशिता। तस्य गजस्य वधेनैव मम दुःखम् अपसरेत्। ततः काष्ठकूटः ताम् वीणारवा नाम्न्याः मक्षिकायाः समीपम् अनयत्। तयोः वार्तां श्रुत्वा मक्षिका वदत्, ममापि मित्रं मण्डूकः मेघनादः अस्ति। शीघ्रं तमुपेत्य यथोचितं करिष्यामः। तदानीं तौ मक्षिकया सह गत्वा मेघनादस्य पुरः सर्वं वृत्तान्तं न्यवेदयताम्। मेघनादः अवदत्, यथाहं कथयामि तथा कुरुतम्। मक्षिके, प्रथमं त्वं मध्याह्ने तस्य गजस्य कर्णे शब्दं कुरु, येन सः नयने निमील्य स्थास्यति। तदा काष्ठकूटः चञ्च्वा तस्य नयने स्फुटयिष्यति। एवं सः गजः अन्धः भविष्यति। तृषार्तः सः जलाशयं गमिष्यति। मार्गे महान् गर्तः अस्ति। तस्य अन्तिके अहं स्थास्यामि, शब्दं च करिष्यामि। मम शब्देन तं गर्तं जलाशयं मत्वा सः तस्मिन्नेव गर्ते पतिष्यति, मरिष्यति च। अथ तथा कृते सः गजः मध्याह्ने मण्डूकस्य शब्दम् अनुसृत्य महतः गर्तस्य अन्तः पतितः, मृतः च। तथा चोक्तम्, बहूनामप्यसाराणां समवायो हि दुर्जयः। अधुना पाठं पठित्वा अवगच्छामः। एकैकस्य वाक्यस्य विवरणं पश्यामः। पुरा एकस्मिन् वृक्षे एका चटका प्रतिवसति स्म। पुरा इत्युक्ते प्राचीनकाले। एकस्मिन् इत्युक्ते एक इति संख्यावाचक सर्वनाम शब्दस्य सप्तमी विभक्तेः एकवचनम्। वृक्षे इति वृक्ष शब्दस्य सप्तमी विभक्तेः एकवचनम् अस्ति। अतः एक इति पदस्य सप्तमी विभक्ति रूपम् अत्र प्रयुक्तम् अस्ति। एकस्मिन् इति प्रतिवसति स्म इत्युक्ते निवसति स्म अथवा अवसत्। स्म इति भूतकालद्योतकः शब्दः, अर्थात् लट्लकारस्य क्रियापदे स्म योजनेन भूतकालं बोधयति। चटका कुत्र प्रतिवसति स्म? चटका एकस्मिन् वृक्षे प्रतिवसति स्म। पूर्वकाले एकस्मिन् वृक्षे एका चटका निवासं करोति स्म।
कालेन तस्याः सन्ततिः जाता। कालेन इत्युक्ते किञ्चित् कालानन्तरं, जाता इत्युक्ते अभवत्, तस्याः इत्युक्ते चटकायाः, सन्ततिः इत्युक्ते सन्तानः अथवा शिशुः। कस्याः सन्ततिः जाता? चटकायाः सन्ततिः जाता। किञ्चित् कालानन्तरं चटकायाः सन्तानः अभवत् इति अर्थः। एकदा कश्चित् प्रमत्तः गजः तस्य वृक्षस्य अधः आगत्य तस्य शाखां शुण्डेन अत्रोटयत्। अत्रोटयत् इत्युक्ते त्रोटितवान् अथवा भग्नं कृतवान्। प्रमत्तः इत्युक्ते प्रमादी, उन्मत्तः। अधः इत्युक्ते नीचैः। आगत्य इत्युक्ते आगमनं कृत्वा। गजः काम् अत्रोटयत्? गजः शाखाम् अत्रोटयत्। गजः वृक्षस्य शाखां केन अत्रोटयत्? गजः वृक्षस्य शाखां शुण्डेन अत्रोटयत्। तेन किम् अभवत्? एकस्मिन् दिने तत्र एकः गजः आगतः। सः प्रमत्तः आसीत्। सः वृक्षस्य अधः आगतवान्। वृक्षस्य शाखां स्वस्य शुण्डेन भग्नां कृतवान्। चटकायाः नीडं भुवि अपतत्। नीडम् इत्युक्ते पक्षिणः निवासस्थलं। भुवि इत्युक्ते पृथिव्यां। भूशब्दस्य सप्तमी विभक्तेः एकवचने एतत् रूपं भवति। अपतत् इत्युक्ते पतितम्। अपतत् इति पत् धातोः लङ्लकारे प्रथमपुरुषस्य एकवचनम्। चटकायाः नीडं कुत्र अपतत्? चटकायाः नीडं भुवि अपतत्। शाखा भग्ना अभवत्। अतः चटकायाः निवासस्थलं पृथिव्याम् अपतत्। तेन अण्डानि विशीर्णानि। तेन इत्युक्ते नीडस्य भुवि पतनेन। विशीर्णानि इत्युक्ते नष्टानि। कानि विशीर्णानि? अण्डानि विशीर्णानि। नीडं पतितम् इति कारणेन अण्डानि नष्टानि। चटकायाः दुःखं भवति किल? अथ सा चटका व्यलपत्। अथ इत्युक्ते तदनन्तरम्। व्यलपत् इत्युक्ते विलापं कृतवती। वि उपसर्गपूर्वकस्य लप् धातोः लङ्लकारे प्रथमपुरुषे एकवचनम् अस्ति व्यलपत् इति। अण्डानि नष्टानि इत्यतः सा चटका दुःखेन रोदनं कृतवती। तस्याः विलापं श्रुत्वा काष्ठकूटः नाम खगः दुःखेन ताम् अपृच्छत्। भद्रे, किमर्थं विलपसि? तत्र काष्ठकूटनामकः पक्षी आसीत्। चटकायाः रोदनं सः श्रुतवान्। तस्याः रोदनं श्रुत्वा सः दुःखितः अभवत्। दुःखेन सः काष्ठकूटः चटकां पृष्टवान्। हे भद्रे, किमर्थं रोदनं करोषि? तस्याः इत्युक्ते चटकायाः। विलापम् इत्युक्ते रोदनम्। श्रुत्वा इत्युक्ते श्रवणानन्तरम्। खगः इत्युक्ते पक्षी। ताम् अर्थात् चटकाम् अपृच्छत् इत्युक्ते पृष्टवान्। पृच्छधातोः लङ्लकारस्य प्रथमपुरुषस्य एकवचने रूपं भवति। भद्रे इत्युक्ते सुशीले इति। एतत् सम्बोधनपदम्। काष्ठकूटः किम् अपृच्छत्? काष्ठकूटः भद्रे किमर्थं विलपसि इति अपृच्छत्। चटका वदत्, दुष्टेनैकेन गजेन मम सन्ततिः नाशिता। चटका वदत्
इत्यत्र पदद्वयम् अस्ति, चटका अवदत् इति। अवदत् इत्युक्ते कथितवती। दुष्टे नैकेन अत्र पदद्वयम् अस्ति, दुष्टेन तथा एकेन। दुष्टेन इत्युक्ते धूर्तेन। नाशिता इत्युक्ते मारिता। गजेन का नाशिता? गजेन सन्ततिः नाशिता। सन्ततिः केन नाशिता? सन्ततिः एकेन दुष्टेन गजेन नाशिता। चटका उक्तवती, एकः खलः गजः मम सन्तानं नाशितवान्। तस्य गजस्य वधेनैव मम दुःखम् अपसरेत्। गजस्य इत्युक्ते हस्तिनः। वधेनैव इत्यत्र अत्र पदद्वयम् अस्ति, वधेन तथा एव इति, अर्थात् मारणेनैव। अपसरेत् इत्युक्ते दूरीकृतं भवेत् अथवा समाप्तं भवेत्। अत्र अप उपसर्गः अस्ति। श्रीधातोः लङ्लकारे प्रथमपुरुषे एकवचनम्। चटकायाः दुःखं कथम् अपसरेत्? चटकायाः दुःखं गजस्य वधेन एव अपसरेत्। तस्य गजस्य संहारेण एव मम दुःखं दूरीकृतं भविष्यति, अहं शान्तिं च प्राप्स्यामि। ततः काष्ठकूटः तां वीणारवा नाम्न्याः मक्षिकायाः समीपम् अनयत्। तस्मात् स्थानात् काष्ठकूटः चटकाम् एकस्याः मक्षिकायाः समीपं नीतवान्। मक्षिकायाः नाम आसीत् वीणारवा इति। रवः इत्युक्ते ध्वनिः, स्वरः। तस्याः कण्ठस्वरः वीणायाः ध्वनिः इव अस्ति, अतः सा वीणारवा। ततः इत्युक्ते तदनन्तरम्। ताम् इत्युक्ते चटकाम्। नाम्न्याः इत्युक्ते नामिकायाः। नाम्नी इति शब्दस्य षष्ठी विभक्तेः एकवचनम्। समीपम् इत्युक्ते निकटम्। अनयत् इत्युक्ते नीतवान्। नीधातोः लङ्लकारस्य प्रथमपुरुषस्य एकवचने अनयत् इति रूपं भवति। काष्ठकूटः कां मक्षिकायाः समीपम् अनयत्? काष्ठकूटः चटकां मक्षिकायाः समीपम् अनयत्। मक्षिकायाः नाम किम्? मक्षिकायाः नाम वीणारवा इति। कस्याः समीपम् अनयत्? वीणारवा नाम्न्याः मक्षिकायाः समीपम् अनयत्। तयोः वार्तां श्रुत्वा मक्षिका वदत्, ममापि मित्रं मण्डूकः मेघनादः अस्ति। तयोः इत्युक्ते चटका काष्ठकूटयोः। वार्ताम् इत्युक्ते वार्तालापम् अथवा कथनम्। श्रुत्वा इत्युक्ते श्रवणानन्तरम्। अवदत् इत्युक्ते उक्तवती। वद् धातोः लङ्लकारस्य प्रथमपुरुषस्य एकवचने भवति। तयोः वार्तां श्रुत्वा का अवदत्? तयोः वार्तां श्रुत्वा मक्षिका अवदत्। मक्षिका किम् अवदत्? मक्षिका ममापि मित्रं मण्डूकः मेघनादः अस्ति इति अवदत्। सा मक्षिका तयोः चटकायाः काष्ठकूटस्य च मुखात् वृत्तान्तं श्रुतवती। तयोः वचनं श्रुत्वा सा मक्षिका उक्तवती यत् मम मित्रम् एकम् अस्ति। सः एकः मण्डूकः अस्ति, तस्य नाम मेघनादः अस्ति। सः उपायं सूचयिष्यति। शीघ्रं तमुपेत्य यथोचितं करिष्यामः। शीघ्रम् इत्युक्ते झटिति। तमुपेत्य अत्र पदद्वयम् अस्ति, तं तथा उपेत्य।
उपेत्य अर्थात समीपं गत्वा अथवा मिलित्वा। तमुपेत्य इत्युक्ते मेघनादं मिलित्वा। यथोचितम् अत्र पदद्वयं यथा उचितम् इति अस्ति। यथोचितम् इत्युक्ते यथा योग्यम् अथवा उपयुक्तम्। मक्षिका अवदत् यत् मम मित्रस्य मेघनादस्य समीपं गच्छामः, मेघनादस्य साहाय्यं स्वीकुर्मः। तस्य समीपं गत्वा तं मिलित्वा विचारं करिष्यामः, तदनन्तरं यथा अपेक्षितं तथा करिष्यामः। तदानीं तौ मक्षिकया सह गत्वा मेघनादस्य पुरः सर्वं वृत्तान्तं न्यवेदयताम्। चटका, काष्ठकूटः च मक्षिकया सह मेघनादस्य निकटं गतवन्तौ। सर्वां घटनां तस्य पुरतः विनिवेदितवन्तौ। तौ इत्युक्ते चटका, काष्ठकूटौ। पुरः इत्युक्ते सम्मुखे। वृत्तान्तम् इत्युक्ते कथां। न्यवेदयताम् इत्युक्ते श्रावितवन्तौ। नि उपसर्गपूर्वक विद् धातोः लङ्लकारस्य प्रथमपुरुषे द्विवचने न्यवेदयताम् इति रूपं भवति। कौ न्यवेदयताम्? तौ अर्थात् चटका, काष्ठकूटौ न्यवेदयताम्। किं न्यवेदयताम्? सर्वं वृत्तान्तं न्यवेदयताम्। वृत्तान्तः कः? एकः उन्मत्तः गजः आगतः, सः चटकायाः अण्डानि नाशितवान् इति वृत्तान्तः अस्ति। कस्य पुरः सर्वं वृत्तान्तं न्यवेदयताम्? मेघनादस्य पुरः सर्वं वृत्तान्तं न्यवेदयताम्। तदा मेघनादः किम् अकरोत् इति पश्यामः। मेघनादः अवदत् यथाहं कथयामि तथा कुरुतम्। मेघनादः इति मण्डूकस्य नाम अस्ति। अवदत् इत्युक्ते उक्तवान्। यथाहम् अत्र पदद्वयम् अस्ति, यथा अहं च। कथयामि इत्युक्ते वदामि। कुरुतम् इति क्रिधातोः लोट्लकारे मध्यमपुरुषे द्विवचने भवति। मेघनादः किम् अवदत्? मेघनादः यथाहं कथयामि तथा युवां कुरुतम् इति अवदत्। वार्तां श्रुत्वा मेघनादः उक्तवान्, अहम् उपायं वदामि। यथा अहं वदामि तथा युवां कुरुतम्। एवं सः मण्डूकः मक्षिकां, काष्ठकूटं च उपायं सूचयति। मक्षिके, प्रथमं त्वं मध्याह्ने तस्य गजस्य कर्णे शब्दं कुरु, येन सः नयने निमील्य स्थास्यति। मक्षिके इति मक्षिका शब्दस्य सम्बोधनस्य एकवचनम्। त्वम् इत्युक्ते मक्षिका। शब्दम् इत्युक्ते ध्वनिम्। येन इत्युक्ते येन कारणेन, अर्थात् शब्देन। सः इत्युक्ते गजः। नयने इत्युक्ते नेत्रे। नयनशब्दस्य द्वितीया विभक्तेः द्विवचने नयने इति रूपं भवति। निमील्य इत्युक्ते निमीलनं कृत्वा अथवा पिधाय। स्थास्यति इत्यत्र स्थाधातुः अस्ति। लृट्लकारे प्रथमपुरुषे एकवचनरूपम् अस्ति। स्थास्यति इति भविष्यत्काले। मेघनादः गजस्य मारणार्थम् उपायं वदति। मध्याह्नकाले मक्षिका गजस्य कर्णे शब्दं करोतु, तदा मक्षिकायाः मधुरस्वरं गजः शृणोति।
सः आनन्देन नेत्रे निमीलयति, तदा सः द्रष्टुं न शक्नोति। गजस्य कर्णे का शब्दं कुर्यात्? गजस्य कर्णे मक्षिका शब्दं कुर्यात्। शब्दकारणेन किं भविष्यति? शब्दकारणेन गजः नेत्रे निमील्य स्थास्यति। गजः कथं स्थास्यति? गजः नयने निमील्य स्थास्यति। तदा काष्ठकूटः चञ्च्वा तस्य नयने स्फुटयिष्यति। तदा इत्युक्ते तस्मिन् काले। चञ्च्वा इत्यत्र चञ्चु इति उकारान्तस्त्रीलिङ्गशब्दः अस्ति। तृतीया विभक्तेः एकवचनम् अस्ति। स्फोटयिष्यति इत्युक्ते स्फोटनं करिष्यति, छेत्स्यति। काष्ठकूटः चटकायाः कृते तस्मिन् समये गजस्य नेत्रे छेत्स्यति। काष्ठकूटः कया नयने स्फोटयिष्यति? काष्ठकूटः चञ्च्वा नयने स्फोटयिष्यति। काष्ठकूटः चञ्च्वा कस्य नयने स्फोटयिष्यति? काष्ठकूटः चञ्च्वा गजस्य नयने स्फोटयिष्यति। एवं सः गजः अन्धः भविष्यति। एवम् इत्युक्ते एवं प्रकारेण अथवा रीत्या। काष्ठकूटः नेत्रे स्फोटयिष्यति। गजः किमपि द्रष्टुं न शक्नोति, अर्थात् सः अन्धः भविष्यति। अन्धः इत्युक्ते नेत्रहीनः। कः अन्धः भविष्यति? गजः अन्धः भविष्यति। एवं प्रकारेण नेत्रच्छेदनानन्तरं सः गजः नेत्रहीनः भविष्यति। तृषार्तः सः जलाशयं गमिष्यति। तृषार्तः इत्यत्र पदद्वयम् अस्ति, तृषा आर्तः इति। तृषा इत्युक्ते पिपासा, आर्तः इत्युक्ते पीडितः। तृषार्तः इत्युक्ते पिपासया पीडितः। जलाशयम् इत्युक्ते सरोवरम्। गजः कुत्र गमिष्यति? गजः जलाशयं गमिष्यति। पिपासया पीडितः सः गजः सरोवरं प्रति चलिष्यति। मार्गे महान् गर्तः अस्ति। अत्र महान् इत्युक्ते गाढः, गर्तः इत्युक्ते दरः। गर्तः कुत्र अस्ति? गर्तः मार्गे अस्ति। सरोवरस्य गमनमार्गे एकः दीर्घः दरः अस्ति। तस्य अन्तिके अहं स्थास्यामि, शब्दं च करिष्यामि। तस्य इत्युक्ते गर्तस्य, अन्तिके इत्युक्ते समीपे। अहम् अर्थात् मेघनादः। स्थास्यामि इत्युक्ते भविष्यामि। कः शब्दं करिष्यति? मेघनादः शब्दं करिष्यति। मेघनादः कस्य अन्तिके शब्दं करिष्यति? मेघनादः गर्तस्य अन्तिके शब्दं करिष्यति। तस्य गर्तस्य समीपे स्थित्वा अहं ध्वनिं करिष्यामि इति मण्डूकः मेघनादः वदति। मण्डूकस्य ध्वनिकारणेन किं भविष्यति? मम शब्देन तं गर्तं जलाशयं मत्वा सः तस्मिन्नेव गर्ते पतिष्यति, मरिष्यति च। मम शब्देन इत्युक्ते मण्डूकस्य ध्वनिना। गर्तम् इत्युक्ते दरम्। जलाशयम् इत्युक्ते सरोवरम्। मत्वा इत्युक्ते चिन्तयित्वा। तस्मिन्नेव इत्यत्र पदद्वयम् अस्ति, तस्मिन् तथा एव। मण्डूकस्य ध्वनिः यत्र भवति तत्र सरोवरः अस्ति इत्यर्थः। अतः सः मम ध्वनिना तं दरं सरोवरं चिन्तयति। सः पिपासितः अस्ति एव, अतः जलार्थं सः गर्ते पादं निक्षिपति, तदा गर्ते पतिष्यति एवं मरिष्यति।
गजः कस्य शब्देन गर्ते पतिष्यति? मेघनादस्य शब्देन गर्ते पतिष्यति। गजः कं जलाशयं चिन्तयति? गजः गर्तं जलाशयं चिन्तयति। किं मत्वा गजः गर्ते पतिष्यति? गर्तं जलाशयं मत्वा गजः गर्ते पतिष्यति। अथ तथा कृते सः गजः मध्याह्ने मण्डूकस्य शब्दम् अनुसृत्य महतः गर्तस्य अन्तः पतितः मृतः च। तथा इत्युक्ते तेन प्रकारेण अथवा तद्रीत्या, शब्दम् इत्युक्ते ध्वनिम्, अनुसृत्य इत्युक्ते अनुसरणं कृत्वा, महतः इत्युक्ते गाढस्य, गर्तस्य इत्युक्ते दरस्य, कः गर्तस्य अन्तः पतितः मृतः च। गजः गर्तस्य अन्तः पतितः मृतः च। गजः कथं पतितः मृतः च? गजः शब्दं श्रुत्वा पतितः मृतः च। तदनन्तरं ते एवं कृतवन्तः। मध्याह्ने मक्षिका गजस्य कर्णे ध्वनिं कृतवती। मक्षिकायाः ध्वनिं श्रुत्वा यदा गजः नेत्रे निमीलितवान् तदा काष्ठकूटः तस्य नेत्रे स्फोटितवान्। तदा सः गजः जलस्य निमित्तम् अन्वेषणं कृतवान्। एकस्य गर्तस्य समीपे मण्डूकः ध्वनिं कृतवान्। एवं कृते सः गजः मध्याह्ने मण्डूकस्य ध्वनिम् अनुसृत्य गाढस्य दरस्य अन्तर्भागे पतितवान् एवं मरणं प्राप्तवान्। तथा चोक्तं बहूनामप्यसाराणां समवायो हि दुर्जयः। बहूनामप्यसाराणाम् अत्र पदत्रयम् अस्ति। बहूनाम् अपि असाराणाम् इति। बहूनाम् इत्युक्ते अनेकेषाम्, असाराणाम् इत्युक्ते निर्बलानां तथा दुर्बलानां, समवायः इत्युक्ते सङ्घटनं, समूहः, हि इत्युक्ते निश्चयेन, दुर्जयः इत्युक्ते जयः, दुःसाध्यः। कः दुर्जयः? समवायः दुर्जयः। केषां समवायः दुर्जयः? बहूनाम् असाराणां समवायः दुर्जयः। अस्यां कथायां चटकायाः आपत्कालः आगतः। तस्य कष्टदायकः गजः आसीत्। गजः सबलः किन्तु चटका निर्बलः आसीत्। किन्तु काष्ठकूटः, मक्षिका, मण्डूकः च चटकायाः सहायं कृतवन्तः। एवं निर्बलाः बहवः मिलित्वा कार्यं कृतवन्तः। अतः गजस्य पराजयः शक्यः अभवत्। अतः एवं कथितम् अस्ति यत् निर्बलः एकाकी भवति चेत् सः किमपि कर्तुं न शक्नोति। किन्तु यदि निर्बलाः सङ्घटिताः भवन्ति तर्हि तेषाम् एकीकरणेन शक्तिः भवति। तदा तेषां पराजयः न भवति। यदि सङ्घटिताः भवामः तर्हि कष्टस्य परिहारः सुकरः भवति। एतावता समवायो हि दुर्जयः इति एकादशपाठस्य सविवरणं पाठवाचनं समाप्तम्। अभ्यासभागे पुनर्मिलामः। धन्यवादः।